श्रीमतः रुद्रोद्भवस्य रुद्रोद्भवस्य साई बाबा महादेवस्य शिवानमदेवस्य शिवानमदेवस्य शिवाय श्रीमहादेवाय टिकट ఉందా అర్జెంట్ టికెట్ ఉందా రండి లోపల టికెట్ ఉందా అర్జెంట్ టికెట్ ఉందా లేకుంటే सिद्धेश्वर भगवान की जय। ज्ञातम यज्ञाय गातम यज्ञपतये देवी स्वस्तिरस्त्रः ईशान्यस्पत्य हस्तदोषोऽहं लयञ्चमि लोहञ्चमि दीर्घाक्षमि वितृञ्चमि वेञ्चमि सुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्म च दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सद्विवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं वनिपतिवेष्टितशोभितलिङ्गं दर्शशुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवरपुष्पसदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकं विधं पुण्यं यमटे शिवसन्निधौ शिवलोकमोक्ते त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रियायिनं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं दिशाकैतनपत्रैच्छा अच्युतैकमले एकबिल्वं शिवार्पणं काशीक्षेत्रवासञ्च कालभैरवदर्शनष्टा एकबिल्वं शिवार्पणं एकबिल्वं शिवार्पणं बिल्वाणं दर्शनं पुण्यं स्पर्शाणं पापनाशनं अघोरपापसंहारं एक सेतुबन्धे रामेशं नागेशं द्वारकां
आयुष्यन्तेनादीय एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् साक्षात् विद्महे ओम रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय पदे नमः। श्री विष्णुराज्ञया प्रवर्तमानस्य भागे कृष्णा गोदावरी और मध्ये महाशिवक्षेत्र शिवा राम शालिवार्षिके पुनश्चर्याय विश्वासनाथ मंत्रे शिवाय नमः। राजा रामचंद्र भगवान की जय। पवन రాలేదు దేవే బాబాయ్ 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 తీసుకో ఓం నమః శివాయ ఓం నమః శివాయ ఓం నమః శివాయ ఎక్కబో రేకొచ్చు
Shiva.